ओम कक्षा स्वीकुर्मः। ओके, अस्तु। अचिन्त्य व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः महेश्वरः गुरु साक्षात् साक्षात् ब्रह्म परब्रह्म तस्मै तस्मै श्री श्री गुरवे गुरुवे नमः। नमः। ॐ सहना भवतु सहनौ सहनौ भुनक्तु भुनक्तु सह सह वीर्यं वीर्यं करवावहै करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ गुरुचरणकमलेभ्यो नमः। सर्वेभ्यो नमः। नमो नमः मित्राणि। श्री राम जय राम जय जय राम। श्री राम जय राम जय जय राम जय जय राम। जय राम। श्री राम जय राम जय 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 राम। श्री राम। राम जय राम जय राम राम जय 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 जय। राम। नमो नमः मित्राणि। अस्माकं अस्माकम् अध्ययनं प्रचलति सूर्य सिद्धान्ते स्पष्टाधिकारे। स्पष्टाधिकारे ये विषया अस्माभिः पठिताः अधीताः ते वर्तन्ते। तर्हि सर्वादौ कालस्य अदिश्यरूपाणि यानि भवन्ति तेषां विषये चर्चा जाता। अदिश्यरूपाः कालस्य मूर्त्यो भग्नाश्रिताः। अदिश्यरूपा कालस्य मूर्त्यो भग्नाश्रिताः शीघ्रमन्दोच्च पाताख्या ग्रहाणां गतिहेतवः। शीघ्रोच्च मन्दोच्च पातः एते ग्रहाणां गतिकारकाः भवन्ति। ग्रहेषु या गति पूर्वापरा दक्षिणोत्तरा अस्माभिः दृश्यते तत्तत् कारणभूताः एते त्रयः एव। तर्हि शीघ्रोच्च मन्दोच्च पाताख्याः एते त्रयः एव गतिमूलकाः वर्तन्ते। ग्रहेषु या गतिः अस्माभिः यदि दृश्यते तत्तत् कारणं भवति एते त्रयः एव। तर्हि ततः आरभ्य अस्माभिः स्पष्टाधिकारे यद् अधीतं तस्य सारम् उक्त्वा अग्रे चलामः। अत्र स्पष्टाधिकारस्य औचित्यं वर्तते। स्पष्टाधिकारस्य औचित्यं वर्तते ग्रहाणां स्पष्टीकरण कथं भवेत् इति स्पष्टाधिकारे अस्माभिः ज्ञायते। स्पष्टाधिकारे अस्माभिः ज्ञायते यत् ग्रहाणां स्पष्टा स्थितिः कस्मिन् राश्यंस कलाविकलायाम् अस्ति। यतो हि स्पष्टग्रहाणाम् आधारेण स्पष्टफलादेशः भवितुमर्हति। भास्कराचार्येण अस्मिन् विषये उच्यते यात्रा विवाहोत्सवजातकादौ खेटैः स्फुटिदैव फलस्फुटत्वं स्यात् प्रोच्यते तेन नभश्चराणां स्फुटक्रियादिगणितज्ञखेद्याम्। अयि भो मित्राणि, यात्रा विवाहोत्सवजातकादौ खेटैः स्फुटिदैव फलस्फुटत्वं। फलस्य स्फुटता स्पष्टग्रहाणाम् आधारेणैव भवितुमर्हन्ति। अतः स्पष्टग्रहाणाम् आवश्यकता वर्तते, प्रयोजनं वर्तते। एतत् प्रयोजनं वर्तते स्पष्टग्रहाणां। तर्हि स्पष्टग्रहः कः तदा एतस्मिन् विषये उच्यते। तदा गणितागत आगतग्रहः वेदेन यः ग्रहः अन्योः ग्रहयोः ऐक्यता यदि भवति चेत् अर्थात् द्विगणितज्ञ नाम गणितज्ञ ग्रह नाम स्पष्ट ग्रह इति शास्त्रे अस्माभिः पठितम् एव। अत्र तर्हि ग्रहाणां ये गतिकारकाः अस्माभिः अधीताः तत्र शीघ्रोच्च मन्दोच्च नामक। तर्हि शीघ्रोच्च मन्दोच्च नामक स्थानं यद् वर्तते तद् स्थानं वर्तते
ग्रहाणां पूर्वापरा या गति भवति। पूर्वापरा नाम ग्रहा पश्चिमे गच्छन्ति इति दृश्यन्ते, परन्तु वस्तुतः ग्रहाणां गति तु पूर्वस्यां दिशि एव। ग्रहाः सर्वदा प्रागतित्वं ग्रहाणां भवन्ति, अतः ग्रहाणां प्रागतित्वम् इत्यस्य ज्ञानाय शीघ्रोच्च मन्दोच्चपातानां ज्ञानं, शीघ्रोच्च मन्दोच्चानां ज्ञानम् अस्माभिः क्रियते। यतो हि मध्यमाधिकारे एव अस्माभिः ग्रहाणां प्रागतित्वं कथं तस्मिन् विषये मध्यमाधिकारे एव अस्माभिः श्रुतं। पश्चाद् विजन्तोति जवान नक्षत्रैः सततं ग्राः, जीयमानास्तु लम्बन्ते तुल्यमेव सममार्गगाः। प्रागतित्वं मतस्तेषां भग्नं प्रत्यहङ्गति, परिणावशाद् भिन्ना तद्वशाद् भानि भुञ्जते। अनयोः श्लोकयोः आधारेणैव ग्रहाणां प्रागतित्वम् अस्माभिः 25-26 श्लोकयोः अस्माभिः अधीतं। ग्रहाणां प्रागतित्वं कथं भवति, तर्हि ग्रहाणां प्रागतित्वं यद् वर्तते तत्र कारणभूताः ये वर्तन्ते शीघ्रोच्च नामक स्थानं, मन्दोच्च नामक स्थानं। तर्हि शीघ्रोच्च नामक स्थानं प्रवह वायुना ग्रहान् प्रेरयन्ति, तर्हि तेषां ग्रहाणां पूर्वस्यां दिशि गमनं भवेत्। तर्हि तेन गमनेन एव ग्रहाणां भग्नपूर्तिः जायते। भग्नपूर्ति ग्रहाणां भवन्ति। तर्हि ग्रहाणां भग्नपूर्तिः यदा भवति तदा यदा मेषादारभ्य मीनान्तं यदि भवति चेत् तदा ग्रहाणां 12 राशीनां भोगेन एव भग्नपूर्तिः भवति सर्वेषां ग्रहाणां। तत्र प्रागतित्वद्वारा मेषादि राशीनां भग्नपूर्तिः भवति। अतः किं कर्तव्यम्, अत्र शीघ्रोच्च मन्दोच्च नामक स्थानस्य अपि मध्यमा स्थितिः अस्माभिः मध्यमाधिकारे साधिता। तेषाम् आधारेण एव ग्रहाणां स्पष्टीकरणम् अस्माभिः ज्ञातुं शक्यते। तर्हि कथं प्रभावयन्ति इत्यस्य उदाहरणमपि मया उपस्थापितं, पुनः एकवारम् उपस्थापयामि। हम आपके हैं कौन इति चलचित्रं प्रायः ये वरिष्ठाः वर्तन्ते ते तु दृष्टवन्तः, परन्तु ये युवानः ते कदाचित् दृष्टवन्तः न वा तद् विषये न वक्तुं शक्यते। तत्र उत्सवे, कस्मिन् उत्सवे, तर्हि पिल्लो यद् वर्तते, पिल्लो नाम शिरस्य अधः यद् स्थापितं विशेषं यद् वर्तते तद् भवति तर्हि तकिया इन हिंदी भाषायां तस्य कृते शब्दः भवति। तर्हि तत्र हस्ते स्वीकृत्य तस्य म्यूजिक प्रचलति। म्यूजिक यदा प्रचलति तत्र तस्य हस्तान्तरणं भवति। पिल्लो तकियायाः हस्तान्तरणं भवति। यदा म्यूजिक ऑफ क्रियते चेत्, यदि म्यूजिक संगीत यदा तस्य स्विच ऑफ क्रियते चेत् तदा तस्य कृते कश्चन कार्यः या किमपि कार्यं तस्य कृते दीयते तस्मिन् समये। अत्र यथा पिल्लो अग्रे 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 चालनं पिल्लो इत्यस्य भवति, तद्वतेव अत्र शीघ्रोच्च मन्दोच्च नामक स्थानं तर्हि हस्तान्तरणं करोति, अर्थात ग्रहान् प्रेरयन्ति, अग्रे अग्रे प्रेरयन्ति। अतः चुम्बकवत् एतेषां शीघ्रोच्चानां मन्दोच्चानां प्रभावः अस्माभिः दृश्यमानं तु नास्ति, परन्तु प्रभावः तु दृश्यते एव। वस्तुतः तत्र कारणं प्रवाहवायु अपि अस्ति। प्रवाहवायु द्वारा एव शीघ्रोच्च मन्दोच्च नामक स्थानं ग्रहान् प्रेरयन्ति, तेन ग्रहाणां प्रागतित्वं भवति। एवमेव शीघ्रोच्चानां मन्दोच्चानां प्रभावः तु अस्माभिः दृष्टः। तर्हि पातस्य प्रभावः कः, पातस्य कार्यं किं, सर्वादौ पातस्य लक्षणं किं, स्वविमण्डल
क्रान्तिवित्तयोः सम्पातौ भवतः सूर्यः क्रान्तिवित्ते भ्रमति, चन्द्रादिग्रहाः स्वस्वविमण्डले भ्रमन्ति। चन्द्रादिग्रहाः स्वस्वविमण्डले भ्रमन्ति, सूर्यः क्रान्तिवित्ते भ्रमति। यदा सूर्यः क्रान्तिवित्ते भ्रमति, चन्द्रादिग्रहाः स्वस्वविमण्डले भ्रमन्ति, तेन क्रान्तिवित् चन्द्रविमण्डलयोः सम्पातौ भवतः। पूर्वे यः सम्पातः तस्य संज्ञा भवति राहु इति, पश्चिमे यः सम्पातः भवति तस्य संज्ञा भवति केतु। केतु। एवमेव अन्येषां ग्रहाणाम् अपि पातस्थानं वर्तते। अन्येषां ग्रहाणां पातस्थानं कथं? क्रान्तिवित् भौमविमण्डल, क्रान्तिवित् भौमविमण्डलयोः पूर्वी पश्चिमी सम्पात स्थानं भौमस्य अपि भवति। एवमेव बुधस्य, शुक्रस्य, गुरोः, शुक्रस्य, शनेः अपि पातस्थानानि भवन्ति। केचन पृच्छन्ति राहो इत्यस्य पातस्थानमपि अस्ति वा? राहु तो पातः एव अस्ति, तस्य पातस्थानं कथम्? अतः चन्द्रस्य यः पातः अस्ति स एव राहु, स एव राहु, तस्य एव संज्ञा पूर्वी पातस्य क्रान्तिवित् चन्द्रविमण्डलयोः पूर्वी सम्पातस्य संज्ञा भवति राहु इति। पश्चिमी सम्पातस्य संज्ञा वर्तते केतु। अयि भो मित्राणि, राहुकेतवश्च तर्हि केवल राहुकेतवस्य संज्ञा चन्द्र पातयोः कृते एव दीयते। अन्येषां पातः एव तस्य पूर्वी पातः, पश्चिमी पातः एव तस्य संज्ञा तत्र दीयते। तर्हि पातः तु अस्माभिः पातस्य लक्षणं किं तद् श्रुतं। तर्हि पातस्य कार्यं किं? पातः किं करोति? पातः ग्रहान् प्रेरयति। कथं प्रेरयति? स्वोच्च मंदोच्च नामक स्थानमपि ग्रहान् प्रेरयति। तर्हि पातस्य वैशिष्ट्यं किं? शीघ्रोच्च मंदोच्च नामक स्थानं तु ग्रहान् पूर्वस्यां दिशि, पश्चिमायां दिशि पूर्वापरागति या वर्तते ग्रहाणां, तत्तद् कारणं वर्तते शीघ्रोच्च मंदोच्च नामक स्थानं। परन्तु पात तथा न क्रियते। पातः ग्रहान् प्रेरयति, ग्रहेषु गतिकारकः अपि पातः अस्ति, परन्तु पातः पूर्वापरा गतिं न उत्पादयति। पातस्य कार्यं वर्तते दक्षिणोत्तरा गति इत्यस्य दायित्वं वर्तते पातस्य। पातः ग्रहान् दक्षिणोत्तरे प्रेषयति। कथम्? एवम् अत्र पश्यन्तु। कङ्कणं स्वीकृत्य आगतोऽस्मि। माता नयना देवी मातायाः द्वारे अस्मि। तर्हि ततः एव कक्षा अद्यतनीयकक्षा प्रचलति। अतः मम भार्यायाः कङ्कणं स्वीकृत्य अत्र आगच्छामि, यतोहि कङ्कणे मा भगवत्याः आशीर्वादं तत्र कदाचित् भवत्येव इति मया भावयामि। अत्र पश्यन्तु, अत्र एकस्मिन् वामे यद् वर्तते वामभागे, तर्हि मम वामः भवतः कदाचित् दक्षिणः। तर्हि वामभागे क्रान्तिवित्तम् इति अनुमीयते। दक्षिणभागे क्रान्ति चन्द्रविमण्डलं। तर्हि वामभागे क्रान्तिवित्तं, दक्षिणभागे चन्द्रविमण्डलम्, अनयोः पूर्वी सम्पात पश्चिमी सम्पात अपि भवति। अनयोः पूर्वी सम्पात पश्चिमी सम्पात। यदि कयोः अपि द्वयोः वृत्तयोः समानान्तर सम्पातः क्रियते चेत् तदा तयोः प्रथम सम्पात अपर सम्पात, पूर्व सम्पात पश्चिम सम्पात, अनयोः अन्तरं भवति 80+100 अंशान्तरम्। तेनैव किं भवति, यदा कुण्डली निर्माणम् अस्माभिः क्रियते तत्र कुण्डली निर्माण प्रसंगे यदा राहु स्पष्टः क्रियते चेत् तदा केतो स्पष्टस्य सौविध्यं भवति। तत्र कथं सौविध्यं तत्र भवति, यदा राहु स्पष्टस्य राश्यंश कला विकला यद् वर्तते तत्र राशि स्थाने यः अंकः वर्तते तस्मिन् अंके 6 योजनेन केतु स्पष्ट इति भवति। केतु स्पष्टः तत्र भवति। यदा केतु स्पष्ट अस्माकं पार्श्वे अस्ति
षड्राशि योजनेन वियोजनेन वा, यतोहि एकस्मात् स्थानात् अत्र पूर्वसम्पातात् पश्चिमसम्पात् अनयोः यावत् अन्तरं भवति तदन्तरं भवति षड्भान्तरम्। योजयतु वा वियोजयतु, अनयोः एकमेव साधनं भवति। अतः राहुस्पष्टः यदा क्रियते तस्मिन् राहुस्पष्टे राश्यङ्के षड्राशियोजनेन केतुस्पष्टः भवति इति राहु केतु स्पष्ट है। अन्येषां ग्रहाणां पात पृथ्वीपातः यदा गण्यते ततः एव षड्राशि योजनेन वियोजनेन वा पश्चिम पातः अन्येषां ग्रहाणामपि ज्ञातव्या। अयि भो मित्राणि, यदा मध्यमग्रहाणां साधनम् अस्माभिः मध्यमाधिकारे कृतं तत्रैव पातस्य साधनं यत्र विहितं वर्तते तत्रैव कश्चन विशेषनिर्देशः प्राप्तः। पातानाम् अथवा मतः, पातानां वामतः गतिः अस्ति। अतः यदा मध्यम राहुकेत्वश्च अस्माभिः ज्ञायते तत्र राहुकेत्वश्च स्थितिः यदि तत्र अस्माभिः प्राप्यते मध्यमा स्थितिः, तत्र भगणसंख्या तु वामतः गच्छतु वा दक्षिणतः, तर्हि अनयोः भगणपूर्ति तु एकमेव। परन्तु पातस्य यह राश्यंश कला विकलात्मक भोगः तत्र मध्यमाधिकार द्वारा पातस्य अस्माभिः प्राप्तः, तत्र तत्र किं विशेषः? तत्र विशेषः अस्ति, तत्र विशेषः वर्तते राश्यंश कला विकला ये वर्तन्ते ते मध्यमग्रहः नास्ति, मध्यमग्रहस्य तत्र स्थितिः नास्ति। यतोहि पातानामथ वामतः तत्र चक्रात् विशोध्यते। तत्र चक्रात् नाम द्वादश राशिषु यद् मानम् अस्माभिः प्राप्तम् अनुपातेन यद् मानम् अस्माभिः तत्र प्राप्तं तं मानं द्वादश राशिषु विशोध्यते चेत् तदैव पातस्य मध्यमा स्थितिः तत्र मध्यमाधिकारे अस्माभिः प्राप्ता। तत्र एवमेव प्रकारेण अन्येषां ग्रहाणां पातस्थानमपि मध्यमपातस्थानमपि मध्यमाधिकारे अस्माभिः प्राप्तमेव। अत्र वैशिष्ट्यं वर्तते पातस्य। पातः ग्रहान् दक्षिणोत्तरे प्रेषयति। तर्हि दक्षिणोत्तरे यदि ग्रहाणां स्थितिः भवति तर्हि दक्षिणोत्तरे नाम कुत्र? तर्हि दिशा तु स्थानाभिप्रायिक एव वर्तते। तर्हि एक चलचित्रं मया दृष्टम् M23 कदाचित् लक्ष्मीनारायण तत्र नाम अस्ति त्रयाणां। तर्हि आचार्यः तस्य चलचित्रस्य नाम ज्ञायते वा? कदाचित् MI3 M3 जी जी। तत्र किं वर्तते? तर्हि सुनील शेट्टी अभिनेता वर्तते, सः वारं वारं पृच्छति। तर्हि यस्य पार्श्वे सः गच्छति सः वदति उपविशतु। तदा सः पृच्छति कस्मिन् आसन्दिका या कस्याम् आसन्दिकायाम् उपविशामः? सः वदति दक्षिणे या आसन्दिका वर्तते तत्र उपविशतु। भवतः दक्षिणे वा मम दक्षिणे? एवमेव बहुवारं तत्र प्रश्नं करोति स्म तत्र चलचित्रे। अस्तु, अत्रापि तथा। दिशा तु स्थानाभिप्रायिक एव अस्ति। अहम् अत्र अस्मि, इतः एव दिशायाः निर्धारणम् अस्ति। सा दिशा एतस्य स्थानस्य एव कृते आवश्यकी वर्तते। परन्तु अन्यद् यद् स्थानं वर्तते तस्य कृते एषा दिशा विरुद्धमपि भवितुमर्हति। अतः दिशा स्थानाभिप्रायिक अस्ति। पूर्वस्थानम् अस्माकं कृते यद् वर्तते अमेरिका देशीयानां तद् स्थानं पश्चिम स्थानं वर्तते। एवमेव यदि अस्माकं पूर्व पश्चिम वर्तते तेषां, तदा उत्तर अपि दक्षिणं वर्तते तेषां दक्षिणस्थानम् अस्माकं कृते उत्तरस्थानं भवति। एवमेव दिशा तु स्थानाभिप्रायिक एव। अतः दिशायाः ज्ञानं यदि कुत्रचित् क्रियते चेत् तत्र आवश्यकं वर्तते दिक्साधनं त्रिप्रश्नाधिकारे तस्मिन् विषये वक्ष्यामि।
अधुना सामान्यस्पर्शः एव क्रियते। अस्तु, तत्र दक्षिणे गमनं भवति, दक्षिणे उत्तरे वा गमनं भवति, पातवशात् दक्षिणे उत्तरे वा गमनं भवति, तत्र किमर्थं पातः ग्रहान् उत्तरे दक्षिणे वा प्रेषयति, विक्षेपयति? तत्र कारणभूतः पातः एव। तर्हि कुतः दक्षिणे कुतः उत्तरे? तदा एतस्मिन् विषये उच्यते क्रान्तिवृत्तात् दक्षिणे उत्तरे वा, क्रान्तिवृत्तात् दक्षिणे उत्तरे वा ग्रहान् प्रक्षेपयति। अतः विक्षेपः क्रान्तिवृत्तात् उत्तर दक्षिणे वा एव भवति। अतः विक्षेपस्य दिशा वर्तते दक्षिणोत्तरा। विक्षेपः सर्वदा दक्षिणोत्तरा एव भवति यदि भवति चेत् इत्यस्य अभिप्रायः वर्तते यदा पातस्थाने एव ग्रहः, चन्द्रः पातस्थाने अस्ति चेत् तदा तस्य पात अभावः। यतोहि पाततुल्य एव ग्रहः अस्ति चेत् तदा राहु स्पष्ट राश्यंश कला विकलाय वर्तते, तद्वतेव चन्द्रस्य राश्यंश कला विकलाय भवति चेत् तदा अनयोः ऐक्यता तत्र दृश्यते। तत्र कदाचित् योगः अपि तत्र भवति। तत्र चन्द्रग्रहण योगः तत्र कदाचित् बहवः दैवज्ञाः तत्र वदन्ति स्म, परन्तु चन्द्रग्रहणम् अस्ति इत्यस्य ज्ञानाय तु सूर्यस्य स्थितिः अपि अपेक्षिता। यदि सूर्यचन्द्रयोः मध्ये षड्भान्तरं स्यात्, राहु स्पष्ट तुल्य यदि चन्द्रः भवति तद्वदेव तथा स्थितिः भवितुमर्हति। परन्तु अत्र पात अभावः कुत्र इत्यस्मिन् विषये चर्चा अत्र क्रियते। पात अभावः भवति यदि ग्रहतुल्य यदि पातस्थानम् अस्ति तस्यैव अभावः विक्षेपस्य। तर्हि कश्चन जातकस्य विवाहोत्सवः निर्धारितः, सः निमन्त्रणपत्र इत्यादिकं ददाति, एवं वदति कि भार्या सहितः विवाह उत्सवे आगन्तव्यं। तर्हि भार्या सहितं विवाह उत्सवे आगन्तव्यं चेत् तदा सः अन्य मित्रस्य या भार्या वर्तते तेषां हस्तं स्वहस्ते स्वीकृत्य आगच्छति। तर्हि तत्र सा च पैटिका तत्र तस्य मुखे स्थापयति। एवं किमर्थं करोति? तर्हि पातः यस्य अस्ति तस्य एव ग्रहः, यः ग्रहः तस्य एव पातः स्वीक्रियते। चन्द्रस्य पातः चन्द्रकृते विक्षेपयति, अन्येषां ग्रहाणां पातः अन्यान् प्रेरयति, न तु चन्द्रपातः। चन्द्रपातः तु राहु केतवश्च। तर्हि राहु केतवश्च चन्द्रम् एव दक्षिणोत्तरे प्रेषयति, न तु अन्यान् ग्रहान्। अतः अन्येषां ग्रहाणां पातस्थानं यद् मध्यमाधिकारे अस्माभिः गणितम्, अस्माभिः संकलितं, तस्य आधारेणेव अन्येषां ग्रहाणां पातस्थानम् अस्माभिः प्राप्यते। पातद्वारा एव विक्षेपः अपि अस्माभिः ज्ञायते। तर्हि विक्षेपस्य दिशा दक्षिणोत्तरे भवति। विक्षेपः नाम क्रान्तिवृत्तात् यावत् उत्तरे वा दक्षिणे, क्रान्तिवृत्तात् यावत् उत्तरे वा दक्षिणे चन्द्रस्य वा ग्रहबिम्बस्य स्थानं वर्तते तावदेव भवति विक्षेपः। विक्षेपः दक्षिणे उत्तरे वा भवितुम् अर्हति। कदा उत्तरे कदा दक्षिणे? यदि मध्यम ग्रहस्य यः राश्यंश कला विकलात्मक मानं वर्तते, यद् मानं मध्यम ग्रहस्य यद् मानं वर्तते ततः न्यूनं यदि तस्य पातस्य मानं भवति चेत् तदा उत्तरदिशि ग्रहस्य स्थानं भवति, अर्थात् क्रान्तिवृत्तात् ग्रहस्थानम् उत्तरे। एतस्य आवश्यकं ज्ञानं, यतोहि स्पष्ट ग्रहस्य लक्षणं भवति दृग्गणितज्ञ गणितद्वारा ग्रहाणां स्थितिः तु सर्वे उपस्थापयन्ति, परन्तु तेषां सम्यक् ज्ञानं तु वेदेनैव भवति। एतद् यद् ग्रहाणां स्थितिः अस्माभिः साधिता, सा स्थितिः समीचीना अस्ति न वा, सटीक् वर्तते न वा,
यतो हि यदि तस्य सटीकता वर्तते तद्वतेव तस्य फलादेशे व्यवहारे तस्य फलादेशे अपि सटीकता भवत्येव इति भास्कराचार्येण पूर्वमेव यात्रा विवाहोत्सवजातकादौ खेटैः स्फुटिदैव फलस्फुटत्वम् एतस्मिन् सूत्रे भास्कराचार्येणैव उक्तम्। अतः ग्रहाण दक्षिणोत्तरे यः पातः प्रेषयति पातस्य मानानि कियत् विक्षेपः चन्द्रस्य भवति मध्यमाधिकारस्य अन्तिम त्रिषु श्लोकेषु मध्यम विक्षेपमानानि उपदिष्टानि वर्तन्ते। तत्र 27+200 कलामितं चन्द्रस्य विक्षेपः। अतः चन्द्रस्य कृते फ्रीडम न दीयते। चन्द्रः अस्ति चेत् तदा तस्य कृते फ्रीडम दातव्यं, तथा नास्ति। चन्द्रस्य सीमाङ्कनम् अस्ति। यत्र अस्माभिः कल्पितं क्रान्तिवृत्तं वर्तते, जोडिक यद् वर्तते, यस्मिन् सूर्यः सञ्चरति, ततः चन्द्रः 70 कला अधिक 200 कलात्मकमानं भवति तस्य परम मध्यम विक्षेपस्य परममानं। तर्हि इतः अधिकं चन्द्रस्य गमनं कदापि न भवति इति प्रायः अस्माभिः ज्ञायते। अतः चन्द्रस्य सीमाङ्कनं भवति 4.25 दक्षिणे उत्तरे वा। कुतः? क्रान्तिवृत्तात् चन्द्रः दक्षिणे उत्तरे वा 4.25 गन्तुं शक्यते। एवमेव चन्द्रस्य अभावः कुत्र? यदा पाततुल्य चन्द्रः तदा अभावः। परं विक्षेपः कदा? यदा 4.25 अन्तर्भवति चन्द्रस्य क्रान्तिवृत्तात्, तावदेव विक्षेपः। एतस्मिन् विषये एव शरः अपि वदामि। केचन विक्षेपः एव शरः इति अनुमीयन्ते, परन्तु तथा नास्ति। अयि भौमित्राणि, विक्षेपशरयोः भेदः। विक्षेपः कः? क्रान्तिवृत्तात् यावत् दक्षिणोत्तरे ग्रहबिम्बं वर्तते तावदेव भवति विक्षेपः। परन्तु शरः कः? क्रान्तिवृत्तीयग्रह नाम क्रान्तिवृत्ते तो सूर्य एव चलति। अतः सूर्यबिम्ब चन्द्रबिम्ब अनयोः दक्षिणोत्तर अन्तरं भवति शरः। तर्हि शरस्य कृते सूर्यबिम्बम् अपि अपेक्षितं, चन्द्रबिम्बम् अपि अपेक्षितम्। कार्यं वर्तते, पातस्य कार्यं वर्तते दक्षिणोत्तरे विक्षेपस्य। पातशरयोः अन्तरं वर्तते। शरस्य कृते बिम्बद्वयम् अपेक्षितं। क्रान्तिवृत्ते सूर्य भ्रमति, तर्हि सूर्यबिम्बमपि अपेक्षितं। तर्हि विमण्डले स्वविमण्डले चन्द्रादिग्रहाः स्वस्वविमण्डले भ्रमन्ति, सा ग्रहः अपि अपेक्षितः। तर्हि यदि चन्द्रबिम्ब सूर्यबिम्बयोः यावत् दक्षिणोत्तरम् अन्तरं भवति तावदेव भवति शरः। शरः विक्षेपः अपि अस्ति, परन्तु विक्षेपः शरः नास्ति। शरः विक्षेपः अस्ति एव, यतोहि क्रान्तिवृत्तात् यावत् दक्षिणे उत्तरे वा ग्रहस्थानं भवति तावदेव विक्षेपः। अत्र क्रान्तिवृत्ते सूर्यस्य स्थानं, चन्द्रस्य स्थानं चन्द्रमण्डले, अनयोः अन्तरं भवति शरः। बिम्बयोः केन्द्र सूर्यबिम्ब चन्द्रबिम्बयोः केन्द्रयोः अन्तरं भवति शरः। अन्येषामपि शरमानं भवति। भौमबिम्बं सूर्यबिम्बम् अनयोः केन्द्रयोः दक्षिणोत्तर अन्तरं नाम शरः। परन्तु विक्षेपस्य परिभाषा पृथक् वर्तते। शर विक्षेप अनयोः ऐक्यमपि कुत्रचित् भवति, परन्तु सर्वत्र ऐक्यं न अस्ति। यत्र शरः अस्ति तत्र विक्षेपः अस्ति एव, परन्तु यत्र विक्षेपः अस्ति तत्र शरः अस्ति न वा तद्विषये गणना कर्तव्या। यतोहि क्रान्तिवृत्तात् यावत् उत्तरे दक्षिणे वा ग्रहस्थानं वर्तते तावदेव विक्षेपः।
यदि क्रांतिवृत्ते सूर्य बिंबम न पश्यामः, ग्रहविमंडले ग्रहबिंबम न पश्यामः, तदा कथं शरस्य आनयनं भवितुमर्हति? यदि ग्रहबिंबम अस्माकं पार्श्वे अस्ति, क्रांतिवृत्तात् ग्रहबिंबम यावत् दक्षिणोत्तरे अस्ति तावदेव विक्षेपः, परन्तु शरस्य कृते पृथक् अस्ति स्थितिः। ग्रहबिंबम ग्रहबिंबयोः केन्द्रयोः दक्षिणोत्तरान्तरं नाम विक्षेपः शरः शरश्च। तर्हि अत्र एतावत् पर्यन्तम् अस्माभिः एतस्य प्रभावः, पातस्य प्रभावः कथं भवति तद्विषये अत्र अस्माभिः अधीतः। तर्हि अत्र विशेषा व्यवस्था कल्पिता। अत्र माँ वैष्णव्याः द्वारे, माँ नयनादेवी मातायाः द्वारे वयम् आगतवन्तः। अत्र माँ भगवत्याः चरणकमलयोः उपविश्य एव कक्षायाः आनन्दं स्वीकुर्मः। अत्र IS ये वर्तते, प्रशासनिक सेवायां ये रताः वर्तन्ते, ते अपि प्रायः आगच्छन्ति। परन्तु अत्र बृहद् पंक्ति, बहु दीर्घा पंक्ति अत्र भवति। यतोहि भक्त भारते भक्त अधिकाः वर्तन्ते। भारत तु संस्कृति भक्तानां देशः प्रदेशः भारतं वर्तते। अत्र तर्हि दीर्घा पंक्ति वर्तते, माँ भगवत्याः दर्शनाय दीर्घा पंक्ति वर्तते। परन्तु यदि प्रशासनिक सेवायां ये रताः वर्तन्ते, ते यदि आगच्छन्ति चेत् तेषां कृते सद्यैव दर्शनं, सद्यैव माँ भगवती नयनादेवी अपि सद्यैव दर्शनं ददाति। किमर्थं? तेषां कृते विशेषा व्यवस्था। यतोहि तेषां कर्माणि तथा अस्ति, तेषां कर्माणि, तेषां परिश्रमं तथा अस्ति। तेनैव परिश्रमेण ते भारतस्य वा देशस्य वा प्रान्तस्य कार्यं सञ्चालयन्ति। अतः तेषां कृते विशिष्टा व्यवस्था अपि भवति। अत्र अपि विशिष्टा व्यवस्था ग्रहेषु। तर्हि कयोः कृते, केषां कृते विशिष्टा व्यवस्था? तर्हि अत्र एतस्मिन् प्रसंगे उच्यते, बुधभार्गवयोः शीघ्रात् तद्वत्पाथो यथा स्थितः तच्छीघ्राकर्षणातौ तु विक्षिप्यते यथोक्तवत्। यथा उक्तं किम् उक्तं? विक्षेपः, विक्षेपमानानि उक्तानि उत्तरमध्यमाधिकारे अन्तिम 3 श्लोकेषु। तर्हि तानि मानानि, मध्यम विक्षेपमानानि तत्र मध्यमाधिकारे उक्तानि। विक्षेपं दक्षिणोत्तरे अस्ति इति अपि उक्तं, पूर्वमेव उक्तं। परन्तु अत्र किम् अस्ति? अत्र विशेषः अस्ति। बुधभार्गवयोः कृते विशेष ट्रीटमेंट, विशेषा व्यवस्था। सा व्यवस्था अस्ति शीघ्रात् तद्वत्पातो यथा स्थितः। यथा पातः ग्रहान् दक्षिणोत्तरे प्रेषयति, तद्वत् विक्षेपः अत्र बुध शुक्रयोः कृते शीघ्रोच्च नामक स्थानं प्रेषयति। अतः दक्षिणोत्तरे ग्रहाणां गमनं भवति, तत्र कारणभूतः भवति पातः। परन्तु बुध शुक्रयोः कृते तथा नास्ति व्यवस्था। बुध शुक्रयोः कृते VIP ट्रीटमेंट, अत्र विशिष्टा व्यवस्था अत्र कल्पिता वर्तते, सा व्यवस्था वर्तते। तर्हि एतेषां पातः दक्षिणोत्तरे न विक्षेपयति अनयोः। तर्हि एतेषां विक्षेपकारकः भवति शीघ्रोच्च नामक स्थानम्। तर्हि किमर्थम् एतयोः कृते किमर्थं VIP ट्रीटमेंट दीयते? यतोहि भूसूर्ययोः मध्ये त्रयाणां ग्रहाणां कक्षा वर्तन्ते। सूर्य बुध, सूर्य भूमि अनयोः मध्ये केषां ग्रहाणां कक्षा वर्तते? तदा एतस्मिन् विषये उच्यते चन्द्रः, चन्द्रस्य कक्षा, बुधस्य कक्षा, शुक्रस्य कक्षा। यदि भूकेन्द्रिक कक्षां स्वीकुर्मः वा सूर्य केन्द्रिक कक्षां स्वीकुर्मः, अनयोः जियोसेंट्रिक और होलियोसेंट्रिक अनयोः कक्षाक्रमयोः मध्ये सूर्य भूमि
सूर्ययोः मध्ये त्रयाणामेव कक्षा। तर्हि तर्हि केषां कक्षा? चन्द्रः, बुधः, शुक्रः। अतः एतेषामेव ग्रहणं भवितुम् अर्हन्ति। चन्द्रस्य ग्रहणं तु अस्माभिः पूर्वमेव ज्ञातम्। अयस्मिन् दिने अपि एतस्मिन् विषये चर्चा जाता, परन्तु सार संक्षेपे एतस् प्रसङ्गेऽस्मिन् एतस्मिन् विषये किञ्चित् वदामि। तर्हि अत्र चन्द्रस्य सूर्ययोः ग्रहणं तु सर्वे स्वीकुर्वन्ति, परन्तु कमलाकर भट्टः भूग्रहणमपि स्वीकुर्वन्ति। ते चिन्तयन्ति यदि सूर्यस्य उपरि यदि अस्माकं स्थितिः स्यात् तदा भूमेः अदर्शनं भवति, भूमेः दर्शनं कदापि न भवति। अतः कथं गुरवः छात्राः चिन्तयन्ति, गुरवः अस्मान् प्रकाशयन्ति, प्रचोदयन्ति, परन्तु गुरु जानाति मम पार्श्वे यत्किमपि ज्ञानम् आगच्छति तत्र मूलभूताः एते छात्राः एव, एते विशिष्टाः एव। यतोहि ते नागच्छन्ति तदा कथं मनसि एतादृशं विशिष्टं ज्ञानं मनसि आगच्छति। अतः अन्योः दृष्टिः समीचीना एव, अन्योः दृष्टिः समीचीना एव। छात्र यदि छात्रं भवामः तदा छात्र भूत्वा दर्शनं भवेत्, यदि शिक्षकः भवामः शिक्षं भूत्वा एव दर्शनं भवेत्। अत्रापि भूमौ उपविश्य सूर्यस्य ग्रहणम् अस्माभिः दृश्यते। यदि सूर्योपरि यदि अस्माकं स्थितिः भवेत्, वस्तुतः 50,000 किलोमीटर दूरे अपि कोऽपि स्थातुं न शक्यते। सूर्यस्य दूरे 50,000 किलोमीटर अपि कोऽपि स्थातुं न शक्यते। तत्र तस्य रश्मि तीक्ष्णरश्म्यः प्रभावात् एव भस्मीभूताः भवन्ति एव। तर्हि परन्तु एतस्मिन् विषये किं विशेषः? एतस्मिन् विषये विशेषः अस्ति। तर्हि सूर्यस्य चन्द्रयोः ग्रहणं तु सर्वे अनुमीयन्ते, परन्तु भूग्रहणं कमलाकर भट्टः स्वीकरोति। कमलाकर भट्टः भूग्रहणमपि स्वीकरोति, परन्तु इतोपि द्वयोः ग्रहयोः ग्रहणं भवति। तर्हि बुधशुक्रयोः अपि ग्रहणं भवति, परन्तु तस्य नाम पृथक् दीयते। तस्य नाम भवति, तस्य नामोल्लेखः भवति पार्गमन। पार्गमन तस्य कृते शब्दः दीयते। पार्गमन, बुधस्य पार्गमनं, शुक्रस्य पार्गमनं, ट्रांजिट ऑफ मर्करी एंड ट्रांजिट ऑफ वीनस तस्य कृते शब्दः भवति। मर्करी इत्यस्य तर्हि सर्कुलर वर्तते। बुधस्य एकस्ताब्द्यां 13 वा 14 वारं तस्य बुधस्य ग्रहणं भवति, अर्थात बुधस्य पार्गमनम्, अर्थात मर्करी ट्रांजिट ऑफ मर्करी भवति। परन्तु शुक्रस्य 8 वर्षेभ्यः सार्ध 8 वर्षेभ्यः पश्चात् सार्ध 5+100 वर्षेभ्यः पुनः 23+100 तर्हि एतद् त्रिवारम् एतस्य आवृत्तिः भवति 8 वर्षाणि यावत्। यथा 2004 मध्ये तर्हि शुक्रस्य पार्गमनम् आसीत्। ततः पश्चात् जून मासे, नवंबर मासे, दिसंबर तर्हि 6 मासः भवति। जून से नवंबर वा दिसंबर मासे, कदाचित् नवंबर वा दिसंबर मासे 2004 मध्ये शुक्रस्य दिसंबर, क्षमा, 6 दिनाङ्कः अस्ति इति तु स्मृतं, परन्तु मासस्य विस्मृतिः जाता। अत्र दिसंबर मासस्य 6 दिनाङ्के 2004 मध्ये शुक्रस्य पार्गमनं जातम्। ततः पश्चात् 2012 मध्ये शुक्रस्य पार्गमनं पुनः तर्हि जून मासे 6 दिनाङ्के तस्य पार्गमनं, शुक्रस्य पार्गमनं मया दृष्टं। तस्य रिकॉर्डिंग अपि कदाचित् कृतं, परन्तु सद्य मम पार्श्वे नास्ति। अयि भो मित्राणि, अत्र
शुक्र बुधयोः कृते विशेषा व्यवस्था। तर्हि किमर्थं विशेषा व्यवस्था? अनयोः कृते शिखरोच्च नामक स्थानमेव एतयोः दक्षिणोत्तरे प्रेषयति। अतः तत्र पातः एव मूलकः अत्र अस्ति। अन्येषां ग्रहाणां कृते यदि गृहे गृहे विशिष्टाः पितामह या वा पितामही यदि बालानां कृते, तर्हि लघु बालः यः अस्ति, लघुत्तम बालः यः अस्ति वा बालिका वर्तते, तेषां कृते चाकलेट् स्वीकृत्य आगच्छन्ति। परन्तु ये युवानः कुमारः अस्ति वा कुमारी वर्तते, सा अपि मातामही वा पितामह प्रति पश्यति कि मम कृते अपि किमपि दातव्यं वर्तते। अत्रापि अन्येषां कृते अपि ग्रहाणां कृते अपि किमपि दातव्यं विशिष्टं वर्तते। तद् किम् अस्ति? विशिष्टं किम् अस्ति अत्र? महत्वान् मण्डलस्यार्कः स्वल्पमेवापकृष्यते, मण्डलाल्पतया चन्द्रस्ततो बहुवपकृष्यते। मण्डलस्य अर्कमण्डलः महत्वात् नाम अर्कमण्डलः वधिदाकारः अस्ति। अतः स्वल्पमेव अपकर्षणं भवति सूर्यस्य। सूर्यबिम्बः अर्कबिम्बः महत् वर्तते, अतः तत्र स्वल्पमेव अपकर्षणं भवति, स्वल्पमेव तस्य गमनं भवति। अतः केवलं मन्दफलसंस्कारेणैव सूर्यः साधितः। अन्येषां ग्रहाणां कृते शीघ्रोच्च मन्दोच्च संस्कारः क्रियते, परन्तु सूर्यचन्द्रयोः कृते केवलं मन्दफलसंस्कारः एव क्रियते। मन्दफलसंस्कारेण एव अन्योः स्पष्टा स्थितिः अस्माभिः प्राप्यते। अतः सूर्यस्य कृते स्पष्टा स्थितिः केवलं मन्दफलसंस्कारेण प्राप्यते। तत्र कारणं किं? तत्र कारणं वर्तते सूर्यबिम्बं महद् वर्तते, अतः स्वल्पमेव अपकर्षणं भवति। एवमेव मण्डलाल्पतया चन्द्र ततो बहुवपकृष्यते। अल्पतया मण्डलं वर्तते चन्द्रस्य, अतः बहु अपकर्षणं तत्र चन्द्रस्य भवति। तत्रापि कारणं वर्तते। अतः चन्द्रस्य अपि केवलं मन्दफलसंस्कारेणैव चन्द्रः साधितः वर्तते। भौमादय पञ्चताराणां ग्रहाणां कृते भौमादय अल्पमूर्तित्वात् अल्पमूर्ति अस्ति। अर्थात् एतेषां भौमादि पञ्चताराग्रहाणां कृते मूर्ति स्वल्पमेव लघु वर्तते। अतः तेषां कृते शीघ्रमन्दोच्च संज्ञकैः एतेषां कृते शीघ्रोच्च मन्दोच्च नामक संस्काराः क्रियमाणाः क्रियन्ते। अतः धनन्नं सुमहत्तेषां गतिवशात् भवेत् आकृष्यमाणा तैरेवं व्योमनीयान्ते निलाहत। अनिल प्रवाह वायु द्वारा एव एतेषां ग्रहाणां गति भवति। अतः प्रवाह वायु तत्र कारणभूता। प्रवाह वायु तु कार्यं करोति, परन्तु तर्हि निमित्तक भवति शीघ्रोच्च मन्दोच्च पात नामक स्थानम्। अतः शीघ्रोच्च मन्दोच्च पात एतेषां यद् कार्यं वर्तते तद् कार्यस्य फलं किमस्ति? शीघ्रोच्च मन्दोच्च पात एतेषां तर्याणां फलं किमस्ति? एतेषां तर्याणां कार्यफलं वर्तते तर्हि ग्रहाणाम् अष्टता गति। वक्रातिवक्रा विक्ला मंदा मंदतरा समा तथा शीघ्रतरा शीघ्रा ग्रहाणामष्टदा गति। वक्रा वक्रा गति, अतिवक्रा अतिवक्रा गति, विकला विकला गति, मंदा मंदा गति, मंदतरा मंदतरा गति, समा समा नाम मध्यमा गति, तथा शीघ्रतरा शीघ्रतरा गति, शीघ्रा शीघ्रा गति, ग्रहाणाम अष्टदा गति। एताः षड्गतयः भवन्ति ग्रहाणां। वक्रा अतिवक्रा। वक्रा नाम यदि ग्रह वक्रत्वं धरति चेत् यदा ग्रहः स्वमार्गे न गच्छति, स्वमार्गे तस्य गमनं नास्ति, स्वमार्गे मार्ग भ्रष्टः यः अस्ति तस्य एव संज्ञा अस्ति वक्रः। वस्तुतः कोऽपि वक्रः नास्ति ग्रहः, परन्तु अस्माकं दृष्टिपथे तस्य वक्रता दृश्यते। तेन कारणेनैव गणित प्रक्रियायाम् अस्माभिः किं क्रियते? गणित प्रक्रियायां तस्य
तस्य तस्य गणित प्रक्रियायां तस्य कृते पृष्ठे गच्छति, विरुद्ध दिशि गच्छति, तत्र तस्य दर्शनं पञ्चाङ्गे उपस्थाप्यते। यस्मिन् राष्ट्रंश कला विकलायाम् अद्य अस्ति, यदि वक्री अस्ति चेत् तदा श्वः अन्यत्र तस्य स्थितिः वर्तते। एवमेव प्रकारेण तर्हि शीघ्रमन्दोच्च संज्ञकैः अर्थात् शीघ्रमन्दोच्चपाठानाम् आधारेण गति भवति। अत्र विकला गति अपि अस्ति। कुत्रचित् पाठभेदः प्राप्यते। कुटिला विकला कुटिला अनयोः साम्यम् अनप्रेडिक्टेबल स्पीड यत्र तत् कदाचित् शीघ्रापि भवति, मन्दापि भवति, वक्रापि भवति, तत्र अनप्रेडिक्ट भवति तत्र स्थिति। अनेनैव तर्हि विकला गतेः ज्ञानं मंदा मंदतरा समा शीघ्रतरा शीघ्रा। अत्र एताः अष्टधा गतयः भवन्ति। एतासु गतिषु अपि विशेषेण किमपि वक्तव्यम्। तदा किं उच्यते? तदा ऋज्विति गति विशेषेण उपस्थाप्यते। ऋज्विति गति कतिधा, तदा एतस्मिन् विषये उच्यते तत्राति शीघ्रा शीघ्राख्या मंदा मंदतरा समा ऋज्विति पंचधा गेया या वक्रा साथि वक्रगा। अत्र अति शीघ्रा मंदा मंदतरा समा एताः पंचधा गतयः भवन्ति ऋज्विति नाम यदि सरल मार्गेण गच्छन्ति। परन्तु वक्रा अतिवक्रा, तर्हि गतिद्वयं नाम वक्रा अतिवक्रा गति भवति। वक्रगति द्विधा, वक्रा अतिवक्रा। ऋज्विति गति पंचधा, शीघ्रा अतिशीघ्रा, मंदा मंदतरा समा। तर्हि एका गति अवशिष्टा स्यात्, तर्हि सा भवति विकला वा कुटिला। गत्यां वा कुटिला गतौ किमस्ति? कुटिला गतौ स्थितिः वर्तते वक्रा अतिवक्रा शीघ्रा मंदा मंदतरा समा। एताः पंचधा गतयः तत्र भवितुमर्हन्ति। वक्रा अतिवक्रा अपि भवितुम् अर्हन्ति। अतः तत्र एतेषां ऋज्विति पंच गतीनां ज्ञानम् अत्र अस्माभिः प्राप्यते। वक्रातिवक्रा अनेन एतस्य ज्ञानमपि अनेन प्राप्यते। अग्रे तर्हि ग्रहाणां प्रयोजनं किं? स्पष्टग्रहाणां प्रयोजनं किं तस्मिन् विषये तत्र उच्यते। तद्गतिवशा नित्यं यथा दिक्तुल्यतां ग्रहा पर्यान्ति तद् प्रवक्ष्यामि स्फुटीकरणम् आदरात्। तदा तद्गतिवशा नित्यं तत्तद् नाम ग्रहाणां या गति भवति, तया गत्या ग्रहा स्वस्वकक्षायां भ्रमन्ति, चलन्ति, अटन्ति। तर्हि दिक्तुल्यतां ग्रहा भवन्ति। तया गत्या एव दिक्तुल्यता ग्रहा अस्माभिः साध्यते। यदि गणितद्वारा अस्माभिः ग्रहाणां स्थितिः यत्र साध्यते, या कापि ग्रहाणां राष्ट्रंश कला विकलादि मानम् अस्माभिः प्राप्तं, तत्र तस्य यदि दृग्तुल्यता न भवति, एफएमरीज द्वारा पंचांगानां निर्माणं प्रायः भवन्ति। अतः भारते इति सौभाग्यं वा दुर्भाग्यम् इत्यस्य समाधानाय भवतः उपरि एव तर्हि भवतः उपरि एव प्रयच्छामि। तर्हि तद् सौभाग्यम् अस्ति वा दुर्भाग्यम् अस्ति? यतोहि भारतस्य ज्ञानपरम्परायां भगवता सूर्येण साक्षात् उद्बोधितं यद् भगवता सूर्येण साक्षात् प्रबोधितं ग्रन्थः सूर्यसिद्धान्तः वर्तते।
तस्य आधारेण पञ्चाङ्गानां निर्माणं भवितुमर्हति, परन्तु एनं त्यक्त्वा एनं त्यक्त्वा तर्हि अन्येषाम् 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 अनुसरणं कुर्वन्ति, तर्हि तत्र किम् अस्ति इति तु स्पष्टमेव। परन्तु समेषां लक्ष्यमेकम्। एफएमरीस् द्वारा पञ्चाङ्गानां निर्माणं भवतु, करणग्रन्थानाम् आधारेण वा पञ्चाङ्गानां निर्माणं भवतु, वा सिद्धान्तग्रन्थानाम् आधारेण पञ्चाङ्गानां निर्माणं भवतु, समेषां कार्यमेकं, स्पष्टग्रहाणां स्पष्टा स्थितिः। तर्हि स्पष्टा ये ये पञ्चाङ्ग निर्माणम् एफएमरीस् द्वारा कुर्वन्ति, वा करणग्रन्थानाम् आधारेण कुर्वन्ति, वा सिद्धान्तग्रन्थानाम् आधारेण कुर्वन्ति, ते वेदेन अपि तस्य सत्यतायाः परीक्षणं कुर्वन्ति न वा, तद् चिन्तनीयम्। यतोहि परीक्षणस्य कालः मध्यमाधिकारे परीक्षणस्य अवसरः तत्र उक्तः। तर्हि यदा सर्वग्रहणं भवति तस्मिन् परिसर्गे उन्मीलन अवस्था द्वारा एव तस्य सत्यतायाः ज्ञानं भवति, यत् चन्द्रस्य स्थितिः समीचीना अस्ति न वा। अत्र तत्तद्गतैवशा नित्यं यथा दिक्तुल्यतां ग्रहा प्रयान्ति तत् प्रवक्ष्यामि स्फुटीकरणम् आदरात्। अतः स्फुटीकरणं प्रवक्ष्यामि, आदरात् स्फुटीकरणं वक्ष्यामि, यतोहि स्फुटीकरणद्वारा ग्रहाणां साधनम् अस्माभिः प्राप्यते। अग्रे अग्रे एतावत्पर्यन्तं सारम् अधिकं सारमस्ति, यतोहि अत्र 14 मनवः अस्ति। 14 मनव मनुवत् एतावत् 14 श्लोकानां सारम् अस्ति। अत्र ज्यापिण्डानां साधनं कथं भवति इत्यस्मिन् विषये अत्र उपस्थाप्यते। ज्यापिण्डानां साधनं कथम् अस्ति? ज्यापिण्डानां साधनाय सर्वादौ किं कर्तव्यम्? राशिलिप्ताष्टमो भागः प्रथमं जातमुच्यते तत्तद्विभक्तलब्धोनां मिश्रितं तद्द्वितीयकम्। राशिलिप्ता, लिप्ता नाम कलात्मकं क्रियते, कलात्मकं मानं क्रियते। एकस्मिन् राशौ 30 अंशाः, 30 अंशेषु षष्टिभिः संगुण्य 18 शतानि कलामितानि भवन्ति। एकराशेः मानं भवति 18 शतानि कलामितानि मानं भवति। तस्य अष्टमो भागः क्रियते। तस्य अष्टमो भागः भवति 25 + 200 कलामितं मानम् अस्ति। प्रथमं जातस्य मानं तद्वदेव भवति। प्रथम ज्यापिण्डस्य मानं भवति तावदेव। राशिलिप्ताष्टमो भागः प्रथमं जातमुच्यते, तस्यैव संज्ञा जातं भवति, प्रथम जातं भवति। अत्र एकवारं गणितद्वारा प्रक्रियाम् उपस्थापयामि। मेरा फोन ऑन है कि नहीं? नहीं हो। धवल जी, जी गुरुजी। अच्छा एक बार मैं आपको वो यानी पोस्ट करता हूँ, आप वो शेयर कर दो, केंद्रीय संस्कृत विश्वविद्यालय वाला जो जी अपडेट किया था ना। जी जी जी। हाँ, करिए धवल जी। करता हूँ अभी।
आओ। हो रहा है क्या स्क्रीन गुरु शेयर? हाँ जी जी, हाँ होगी होगी। आगे नेक्स्ट चलिए। नेक्स्ट। आगे। नेक्स्ट। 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 हाँ बस बस। अत्र पश्यन्तु। राशिलिप्ताष्टमो भागः प्रथमं जातमुच्यते तत्तद्विभक्तलब्धोनां मिश्रितं तद्वितीयकम् आद्येनैवं क्रमाः पिण्डान् भक्त्वा लब्धो न संयुता खण्डकास्युश्चतुर्विंशति विंश विंशज्जातपिण्डकाक्रमादमि। अत्र एकस्मिन् राशौ अष्टादशशतानि कलामितानि भवन्ति। तस्य अष्टमो भागः क्रियते। अष्टमो भागं भवति 25 अधिक 200 कलामितं ज्यामानं भवति। तत्तद् विभक्तनं 25 अधिक 200 इत्यस्मिन् 25 अधिक 200 इत्यस्य एव भागः दीयते। तेन तेन किं प्राप्यते? तेन अस्माभिः एक नेक्स्ट नेक्स्ट स्लाइड। तर्हि एक प्राप्यते। तर्हि एकस्य वियोजनं क्रियते। तत्तद् विभक्त। तद् नाम 225 इत्यस्मिन् 225 इत्यस्य अग्रे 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 धवल जी। अग्रे नेक्स्ट नेक्स्ट नेक्स्ट। वही वही बैक। बैक। ठीक है ठीक है। नेक्स्ट नेक्स्ट। नहीं बैक बैक चलिए बैक। यत्र मानानि उपस्थापितानि। हाँ धवल जी, कृष्ण शर्मा को म्यूट करिए। अत्र ज्या ज्या पिण्डानां मानानि यत्र उक्तानि त्वाश्विनो अङ्काब्धीकृता रूप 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 भूमिधरस्तवः खाङ्काष्टौ पञ्चशून्येषा बाणरूप गुणेन्दवः। अत्र एतेषां मानानि यत्र उपदिष्टानि सर्वादौ किं कर्तव्यं? राशिलिप्ता राशेः लिप्तीकरणं क्रियते। तदा एकस्मिन् राशौ 30 संख्यायां षष्ठीभिः संगुण्यते। तदा भवति 18 कलामितानि। तदा तस्मिन् माने अष्टमी विभज्यते। तदा यद् मानं भवति तद् मानं वर्तते 25 कलामितं मानं। प्रथम ज्यार्धस्य मानं तद् भवति। द्वितीय ज्यार्धस्य मानं किमस्ति? तस्य ज्ञानाय उपक्रमः अत्र उपस्थाप्यते। स का उपक्रमः भवति? स क्रमः भवति तत्तद् विभक्तो न। प्रथम जायाः यद् मानम् अस्ति तस्य ज्यामाने तस्य एव भागः दीयते। 2025 कलायां 2025 इत्यस्य भागः दीयते। तदा एक भवति। एक कलामानं
तर्हि एककलायाः विशोधनं क्रियते 2025 माइनस एक, तदा यद भवति 224 क्षमामि, तर्हि प्रथम ज्यायाः मानं भवति 25+200 इत्यस्मिन् द्वितीय ज्यादस्य मानमपि योज्यते, तद्मानं भवति 24+200, तदा आहत्य संख्या भवति 225 + 224, तदा भवति 49,400 द्वितीय ज्यापिण्डस्य मानं भवति। तस्मिन् माने पुनः 25+200 इत्यस्य भागः दीयते, तदा तदा अंकद्वयं भवति। तदा 224 इत्यस्मिन् 2 यथा भागफलेन प्राप्तं तस्य विशोधनं कृत्वा 222 संख्या भवति। तदा 222 इत्यस्य योगः क्रियते 449 इत्यस्मिन्, तदा 671 संख्या भवति तृतीय ज्यापिण्डस्य। एवमेव प्रकारेण अन्येषां ज्यापिण्डानां मानमपि अस्ति। तर्हि इति तु साधनसूत्रम् अस्ति, परन्तु अत्र ज्यापिण्डानां मानं कथम् अस्ति अत्र पश्यन्तु। तत्त्वाश्विनोः तत्त्व 25 अस्ति, अश्विन 2, 25+200, अंक अब्धीकृता अंक 9 अंकः अस्ति, अब्धि नाम महासागरः 4, कृत नाम कृतयुगस्य 4 पादाः अर्थात 449। तर्हि 49,400 अग्रे भवति रूपभूमिधरर्तवः। तृतीय ज्यापिण्डस्य मानं भवति रूपभूमिधरर्तवः। रूप शब्देन एकस्य ग्रहणम् अस्ति। भूमिधर नाम पर्वतः, सप्त पर्वताः, अतः सप्त। अर्णवः ऋतवः नाम षड् ऋतवः। अंकानां वामतोगति इत्यनेन 1,70,600 कलामितं मानं भवति तृतीया ज्यापिण्डस्य। चतुर्ज्यापिण्डस्य मानं भवति खाङ्काष्टौ। खा नाम 0, अंक नाम 9, अष्ट नाम 8 एव। तदा किं मानम् अस्ति? तस्य मानम् अस्ति 90,800 संख्या। 90,800 संख्या भवति चतुर्थ ज्यापिण्डस्य। एवमेव पंचशून्येषा, पंच नाम 5, शून्य नाम 0, ईश नाम शिवः, 11 ईशाः। अतः आहत्य संख्या या भवति सा भवति 5+1100 मितम्। पंचशून्येषा, पंच नाम 0, पंच नाम 5, शून्य नाम 0, ईश नाम 11। अंकानां वामतो गति इत्यनेन संख्या पंचम ज्यादस्य मानं भवति 5+1100 कलामितानि भवति पंचम ज्यादस्य मानं ज्यापिण्डस्य। तर्हि षष्ठस्य मानं भवति बाणरूपगुणेन्दवः। बाण पंचबाणा कामदेवस्य। रूप शब्देन एकस्य ग्रहणम्। गुण शब्देन तर्हि गुणाः सत्वरजस्तमः। इन्दवः नाम चन्द्रः एकः एव, अर्थात आहत्य संख्या भवति 15+13 कलामितं भवति मानं षष्ठ ज्यापिण्डस्य। सप्तम ज्यापिण्डस्य मानं भवति 0 लोचन पंचैकाश छिद्र रूप मुनिन्दवः। 0 0 लोचन पंच 1 1 एतावत् पर्यन्तम् अस्ति संख्या। 20+15 15+20+15 संख्या वर्तते। तर्हि सप्तम ज्यापिण्डस्य। अष्टम ज्यापिण्डस्य मानं भवति छिद्र रूप मुनिन्दवः। छिद्र नाम 9 छिद्राः शरीरे वर्तन्ते।
रूप शब्देन एकस्य ग्रहणं मुनि सप्तमुनयः इंदु चंद्रः एकः तदा संख्या भवति अष्टम जापिण्डस्य एकोनविंशत्याधिक सप्तदशशतमितं संख्या भवति अष्टम जापिण्डस्य। एवमेव नवम जापिण्डस्य मानमपि अग्रे वियच्चन्द्रातिद्वितीयो। वियत नाम आकाश शून्यम, चंद्र नाम एकः, अतिधिति अतिधिति शब्दः अत्र आयाति। अत्र वेदे प्रयुक्ताः केचन शब्दाः वर्तन्ते। वेदे एकस्मिन् पादे अक्षराणां संख्या आधारेणेव तस्य नामकरणं दीयते। तर्हि यथा अष्टिशब्दः, अष्टिशब्देन षोडशसंख्यायाः ग्रहणम्। एकमन्त्रस्य एकस्मिन् पादे मन्त्रस्य एकस्मिन् पादे यदि षोडश अक्षराणि सन्ति चेत् तदा तस्य संज्ञा भवति अष्टि। यदि एकस्मिन् पादे सप्तदश अक्षराणां संख्या तदा तस्य संज्ञा वर्तते अत्यष्टि। यदि एकस्मिन् मन्त्रे एकस्मिन् पादे एक मन्त्रस्य एक पादे यदि अष्टादश संख्या अस्ति तदा तस्य संज्ञा दीयते धृति। एवमेव यदि एकोनविंशति अक्षराणि एकस्मिन् पादे अस्ति तदा तस्य संज्ञा अतिधिति दीयते। यदि एकस्मिन् पादे 20 अक्षराणां संख्या अस्ति तदा तस्य संज्ञा कृति। यदि 21 अक्षराणां संख्या अस्ति एकस्मिन् पादे तदा तस्य संज्ञा वर्तते प्रकृति। यदि 22 अक्षराणि वर्तन्ते एकस्मिन् पादे तदा तस्य संज्ञा वर्तते आकृति। एवमेव यदि 23 अक्षराणि एकस्मिन् पादे वर्तन्ते तदा तस्य संज्ञा वर्तते विकृति। अतः इति अष्टितः आरभ्य विकृति पर्यन्तं षोडश संख्यात आरभ्य 23 संख्या पर्यन्तम् अंकानां ज्ञानं कथं क्रियते तद् मया उपस्थापितम्। अत्र अत्यष्टि शब्दः अतिधिति शब्दः आयाति। अतः वियत नाम शून्य, चंद्र नाम एकः, अतिधिति नाम सप्तदश, अर्थात संख्या भवति संख्या भवति क्षमामि संख्या भवति 10 + 19 कलामितं मानं भवति नवम जापिण्डस्य। एवमेव गुणरन्ध्राम्बराश्विनः गुणत्रय गुणा सत्वरजतम रंध्र नवरंध्र अंबर नाम आकाश शून्यमेव अश्विनी कुमार द्वौ स्तः। अत्र किम् अस्ति? अत्र भवति 93,200 संख्या वर्तते दशम जापिण्डस्य मानम्। एवमेव अयि भो मित्राणि एकादशतमी चापस्य जापिण्डस्य मानं किमस्ति तद् विषये उच्यते। मुनि षड यम नेत्राणि। मुनि नाम सप्तमुनयः, षड नाम षड संख्या, यम नाम काल, यम नाम यमराज शनिश्च, तर्हि द्विसंख्या यम शब्देन द्विसंख्यायाः, नेत्र शब्देन अपि द्विसंख्यायाः। सप्तषष्ट्याधिक द्वाविंशति शतानि कलामितानि मानं भवति तस्य एकादशतमी जापिण्डस्य। एवमेव अग्रे यद् मानं भवति द्वादशतमी जापिण्डस्य मानं वर्तते चन्द्राग्निकृतदशकः। चन्द्र शब्देन एकः, एक अग्नि तिस्रा अग्नयः, कृत युगस्य 4 पादाः 4, दशका अश्विनी कुमार नाम द्वि। अत्र
संख्या आहत्य संख्या भवति अंकानां वामतो गति इत्यनेन एकत्रिंशत्याधिक चतुर्विंशति कलामितं द्वादश द्वादश जापिण्डस्य मानं भवति। एवमेव एवमेव अग्रे अपि पञ्च पञ्च अष्ट अष्ट विषय पञ्च अक्षिणी नेत्र द्वयम् अत्र त्रयोदशी पिण्डस्य मानं भवति पञ्चाशीत्याधिक पञ्चविंशति शतानि कलामितानि मानं भवति त्रयोदश पिण्डस्य। एवमेव चतुर्दश पिण्डस्य मानं वर्तते कुंजर अश्वी नगाश्विनः। कुंजर नाम हस्ती नाम गजः। अष्टौ गजाः वर्तन्ते अतः कुंजर शब्देन अष्ट संख्यायाः। अश्वी नाम अश्विनी कुमार द्वौ स्तः। नग नाम पर्वताः सप्त पर्वताः सन्ति। अश्विन अंकद्वयम् एतस्य कृते संख्या वर्तते अष्टविंशत्याधिक सप्तविंशति कलामितानि वर्तते चतुर्दश जापिण्डस्य मानम्। एवमेव अग्रे अपि रंध्र पंच अष्टक यमाः। रंध्र शब्देन नव, पंच शब्देन पंच, अष्ट शब्देन अष्ट, अष्टक यम शब्देन द्व्यम् इत्यस्य स्थाने भवति पंचदशी जापिण्डस्य मानं भवति एकोनषष्ट्याधिक अष्टविंशति शतानि कलामितानि भवति। एवमेव नगाद्रि नगाद एवमेव वस्वद्र्यंक यमास्तथा। वसु नाम अष्टवस्वः, अद्रि नाम पर्वताः सप्त, अंक नाम नव, यम नाम द्वि। अत्र अंका नाम वामतो गति इत्यनेन संख्या भवति सप्त अष्ट अष्टसप्तत्याधिक एकोनत्रिंशत् शतकलामितं मानं भवति षोडशतमी जापिण्डस्य। एवमेव षट् पंच लोचन गुणाः। षट् नाम षट्, पंच नाम पंच, लोचन नाम द्वि, गुणाः त्रयः गुणाः सत्वरजतम गुणाः वर्तन्ते। अतः किं संख्या आहत्य संख्या भवति षट्पञ्चाशताधिक द्वित्रिंशत् कलामितं मानम् अस्ति। कदाचित् एक पंक्ति विस्मृता अतः 20 श्लोक संख्याया द्वितीय पंक्तौ एकवारं पठामि। कृत चत्वारः अष्ट अष्ट शून्य शून्य ज्वलना नाम अग्नि कृत। अत्र संख्या भवति सप्तदशी जापिण्डस्य मानं भवति चतुरशीत्याधिक त्रिसहस्रं कलामितं मानं भवति सप्तदशी जापिण्डस्य मानम्। एवमेव नगाद्रि शशिवानया। नग शब्देन सप्त, अद्रि शब्देन सप्त, शशि शब्देन चंद्रः एकः, वहनी शब्देन तिस्रा वहनयः। अत्र आहत्य संख्या भवति अष्टादश जापिण्डस्य सप्तसप्तताधिक एकत्रिंशत् कलामितं मानं भवति अष्टादशतमी जापिण्डस्य। एवमेव एकोनविंशति जापिण्डस्य मानं भवति तद्मानं वर्तते षट् षट् पंच पंच लोचन नाम नेत्रद्वयम् गुण नाम त्रयः गुणाः। एतेषां त्रयः गुणाः वर्तन्ते। अत्र आहत्य संख्या भवति षट्पञ्चाशताधिक द्वात्रिंशत् शतानि कलामितानि मानं भवति नवदशतमी जापिण्डस्य मानम्। एवमेव मानं भवति चंद्र नेत्र अग्निवहनयः। चंद्र एकः, नेत्र द्वयम्, अग्नि तिस्रा, वहनी तिस्रा। अर्थात एकविंशत्याधिक त्रयस्त्रिंशत् कलामितं मानं भवति 20तमी जापिण्डस्य। एवमेव यमाद्रि वहनी ज्वलना
यम नाम यम शनिश्च अत्र यम शब्देन द्विसंख्याया ग्रहणम्, अद्दि शब्देन सप्तसंख्यायाः, वहनी शब्देन तिस्रा, ज्वलना शब्देन तिस्रा तिस्रा एव ज्वलना वर्तते। अतः संख्या भवति द्विसप्तत्याधिक त्रयस्त्रिंशत् त्रयस्त्रिंशत् कलामितं संख्यामानं वर्तते। एवमेव एवमेव अग्रे अपि रूप रंध्र रंध्र नाम नव, शून्य नाम शून्य, अर्णव नाम महासागराः, अग्नेयः नाम तिस्रा अग्नेयः। अत्र आहत्य संख्या भवति 9 अधिक 34 कला कलामितं मानं भवति 22तमी ज्यापिण्डस्य। एवमेव 23तमी ज्यायाः मानम् उपस्थापितं। रूपाग्नि सागर गुणाः। रूप शब्देन एकस्य गणनम्, रूप अद्रि अग्नि अग्नि तिस्रा अग्नेः, सागर नाम चत्वारः सागराः, गुणानां गुणाः त्रय गुणाः वर्तन्ते, सत्वरजतम गुणाः वर्तन्ते। अतः आहत्य संख्या भवति 1त्रिंशताधिक 34 शतमितं मानं भवति 23तमी ज्यापिण्डस्य मानम्। एवमेव वसवग्निकृतवहनयः। वसु शब्देन 8, अग्नि शब्देन तिस्रा, कृत शब्देन चत्वारः, वहनी शब्देन तिस्रा वहनी। आहत्य संख्या भवति 8त्रिंशताधिक चतुर्त्रिशतं पुनः एकवारं। तर्हि चतुर्विंशति ज्यापिण्डस्य मानं भवति 8त्रिंशताधिक अष्ट अष्टत्रिंशताधिक तर्हि चतुर्त्रिंशत् शतमितं कलात्मकं मानम् अस्ति चतुर्विंशति ज्यापिण्डस्य। एवमेव प्रकारेण 24 ज्यापिण्डानां मानम् अत्र अस्माभिः प्राप्यते। एतस्य चित्रं प्रेषयामि। तर्हि अद्य हरि होस्ट दोबारा मुझे दे दीजिए धवल जी। धवल जी, धवल जी। जी गुरुजी जी। हाँ, मम डॉक्टर नरेश दत्त शर्मा हिंदी भाषायां यत्र लिखितं तत्र गत्वा पार्टिसिपेंट उपरि तत्र डॉक्टर नरेश दत्त शर्मा हिंदी भाषायां देवनागर्यां यत् लिखितं तत्र गत्वा तत्र क्लिक करोतु। तत्रैव होस्ट क्रिएट होस्ट आएगा, उसी को क्लिक कर देना। शीघ्रं करोतु। धन्यवाद धन्यवाद। सुधीश महोदय अस्ति वा? सुधीश महोदय, सुधीश महोदय है। हाँ, प्रेषयतु। तर्हि वक्री ग्रहा वक्रिणः कथं भवन्ति तेषां कृते 3 मिनिटात्मकं वीडियो वर्तते, तद् समूहे प्रेषयामि। यतोहि सुधीश महोदयानां पार्श्वे अस्ति। तर्हि सुधीश महोदय सद्य अधुना एव तर्हि कक्षायां नास्ति सुधीश महोदय। तर्हि समूहे प्रेषयामि। तं दृष्ट्वा एकवारं वक्री कथं भवन्ति तद्विषयकं ज्ञानं तत्र तत् वीडियो द्वारा वीडियो द्वारा प्राप्तुं कर्तुं शक्यते। अत्र एतावत्पर्यन्तमेव कक्षा अत्रैव विरम्यते। ओ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। प्रणाम।